भविष्यति न संशयः। चचरासुरसैन्येषु वन्यशीवभूतासनः निःश्वासान मुमुचेयांश्च युद्धमानारणिम्बिका सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मतप्रसादेन भविष्यति न संशयः। सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मतप्रसादेन भविष्यति न संशयः। त एव सद्यः सम्भूता गणा शतसहस्रश युयुधुस्ते परशुर्भि बन्दी पट्टिशै सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मतप्रसादेन भविष्यति न संशयः। सर्वा बाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मतप्रसादेन भविष्यति न